श्रीगणपत्यथर्वशीर्षं हरिः ओं नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तत्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः, त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः, त्वमवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरों। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम्। एतत्तव मनुष्यरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपं। नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः। निचृद्गायत्री छन्दः गणपतिर्देवता। ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं। रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं। भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्। आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये। नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। फलश्रुतिः एतदथर्वशीर्षं योधीते स ब्रह्मभूयाय कल्पते। स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते। स पञ्चमहापापात्रमुच्यते। सायमधीयानो दिवसकृतं पापमनाशयति, प्रातरधीयानो रात्रिकृतं पापमनाशयति। सायं प्रातः प्रयुञ्जानो अपापो भवति, सर्वत्राधीयानोपविघ्नो भवति। धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्याय न देयं, यो यदि मोहात् दास्यति स पापीयान् भवति। सहस्रावर्तनात् यं यं काममधीते तं तमनेन साधयेत्। अनेन गणपतिभिषिञ्चति स वाग्मी भवति। चतुर्थ्यामस्नं जपति स विद्यावान् भवति, स यशोवान् भवति। इत्यथर्वणवाक्यं। ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति। यो दूर्वाङ्कुरैर्यजति स वैष्णवणोपमो भवति। यो लाजैर्यजति स यशोवान् भवति, स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति। यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते।
अष्टौ ब्राह्मणान् सम्यग् ग्राहयित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते, महादोषात् प्रमुच्यते, महापापात् प्रमुच्यते। स सर्वविद् भवति, स सर्वविद् भवति। य एवं वेद इत्युपनिषत्। शान्तिमन्त्रः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात। सर्वतो मां पाहि पाहि समन्तात। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तत्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः। त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः, त्वमवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम्। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम्। एतत्तव मनुष्यरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं। नादः सन्धानं संहिता सन्धिः। सैषा गणेशविद्या गणकऋषिः। निचृद्गायत्री छन्दः गणपतिर्देवता। ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं। रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं। रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं। भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्। आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये। नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। हरिः ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम्। अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात
सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरों। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तव मनुष्यरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निचृद्गायत्री छन्दः गणपतिर्देवता। ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात्तरम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। हरिः ओं नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरों। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तव मनुष्यरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः
सैषा गणेशविद्या गणकऋषिः निश्रितगायत्री छन्दः गणपतिर्देवता। ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। फलश्रुतिः एतदथर्वशीर्षं योधीते स ब्रह्मभूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात्रमुच्यते सायमधीयानो दिवसकृतं पापमनाशयति प्रातरधीयानो रात्रिकृतं पापमनाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्याय न देयं यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिभिषिञ्चति स वाग्मी भवति चतुर्थ्यामस्नं जपति स विद्यावान् भवति स यशोवान् भवति इत्यथर्वणवाक्यं। ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैष्णवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं वेद इत्युपनिषत्। शान्तिमन्त्रः ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ऋणहरणगणेशस्तोत्रम् कैलासपर्वते रम्ये शम्भुं चन्द्रार्धशेखरं षडाम्नाय समायुक्तं पप्रच्छ नगकन्यका पार्वत्युवाच देवेश परमेशा न सर्वशास्त्रार्थपारग उपायं ऋणनाशाय कृपया वद साम्प्रतं। श्रीशिव उवाच सम्यक् पृष्ट्वं त्वया भद्रे लोकानां हितकाम्यया तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय। ॐ अस्य श्रीऋणहरणमहागणपतिस्तोत्रस्य सदाशिवऋषिः अनुष्टुप् छन्दः। श्रीऋणहर महागणपतिर्देवता ग्लौं बीजं गः शक्तिः गौं कीलकं मम ऋणनाशने जपे विनियोगः। ॐ गणेशाङ्गुष्ठाभ्यां नमः ऋणं छिन्धि तर्जनीभ्यां नमः वरेण्यं मध्यमाभ्यां नमः हुं अनामिकाभ्यां नमः नमः कनिष्ठिकाभ्यां नमः फट् करतलकरपृष्ठाभ्यां नमः। ध्यानं सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्।
पञ्चपूजाः सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे हिरण्यकशिप्वादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् फडन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः मन्त्रो यथा ॐ गणेश ऋणं छिन्धीवरेण्यं हुं नमः फट् इमं मन्त्रा पठेदन्ते ततश्च शुचिभावनः एकविंशतिसङ्ख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मासं प्रियतां व्रजेत् बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत् अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितम् लक्षमावर्तनात् सम्यग् वाञ्छितं फलमापुनुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः ऋणहरण महागणपतिस्तोत्रं सम्पूर्णम् नारायणप्रोक्तं गणेशकवचं दशलक्षजपेनैव सिद्धं तु कवचं भवेत् संसारमोहकस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दो बृहति च देवो लम्बोदरः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः ॐ गं हुं श्रीगणेशाय स्वाहा मे पातु मस्तकम् 32 मन्त्रो ललाटं मे सदावतु ॐ ह्रीं श्रीं गमिति वै सततं पातु लोचने तालुकं पातु विघ्नेशः सततं च धरातले ॐ ह्रीं श्रीं क्लीमिति परं सन्ततं पातु नासिके ॐ गौं गं शूर्पकर्णाय स्वाहा पात्वधरौ मम दन्तांश्च तालुके जिह्वां पातु मे षोडशाक्षरः ॐ लं श्रीलम्बोदरायेति स्वाहा गण्डौ सदावतु ॐ क्लीं ह्रीं विघ्ननाशाय स्वाहा कर्णौ सदावतु ॐ श्रीं गं गजाननायेति स्वाहा स्कन्धं सदावतु ॐ ह्रीं विनायकायेति स्वाहा पृष्ठं सदावतु ॐ क्लीं ह्रीमिति काङ्कलं पातु वक्षस्थलं परं करौ पादौ सदा पातु सर्वाङ्गं विघ्ननाशकृत् प्राच्यां लम्बोदरः पातु चाग्नेयां विघ्ननायकः दक्षिणे पातु विघ्नेशो नैऋत्यां तु गजाननः पश्चिमे पार्वतीपुत्रो वायव्यां शङ्करात्मजः कृष्णस्यांशश्चोत्तरे च परिपूर्णतमस्य च ऐशान्यामेकदन्तश्च हेरम्बः पातु चोर्ध्वतः अधो गणाधिपः पातु सर्वपूज्यश्च सर्वतः स्वप्ने जागरणे चैव पातु मां योगिनां गुरुः इत्येतत् कवचं कृष्णो गोलोके दात् स्वयं तु मे मया नारायणेनात्र यमादिसुरसन्निधौ शनैश्चरायार्पितं तत्सर्वसङ्कटतारकं तदवेदं महालक्ष्मी सर्वेभ्यः श्रावितं मया गुरुमभ्यर्च्य विधिवत् कवचं धारयेत्तु यः
कण्ठे वा दक्षिणे बाहौ सोऽपि विष्णुसमो भवेत्। सर्वत्र विजयी पूज्यो भवेत् ग्रहणमात्रतः। भूतप्रेतपिशाचाश्च कूष्माण्डा ब्रह्मराक्षसाः डाकिनी योगिनी यक्ष वेताला भैरवादयः बालग्रहाश्चैव क्षेत्रपालादयस्तथा वर्मणः शब्दमात्रेण पलायन्ते तु भीरवः। ऋजवे गुरुभक्ताय स्वशिष्याय प्रकाशयेत्। अथ गणेशदेवास्याष्टकं वक्ष्ये सुखप्रदं यत्पाठकं स्वयं कृष्णो गणेशोऽवति सर्वदा। ॐ नमोऽन्तः सुसत्त्वाय शिवसत्त्वाय ते नमः। ॐ नमः कृष्णरूपाय शैलजाङ्गाय ते नमः। ॐ नमो वृद्धिविप्राय सत्त्वसंस्थाय ते नमः। ॐ नमः पिण्डरूपाय न्यस्तचित्ताय ते नमः। ॐ नमः सिद्ध्यधिष्ठाय सर्वविद्याय ते नमः। ॐ नमो गोपुरत्रात्रे मात्राज्ञापाय ते नमः। नमोऽस्त्वलक्ष्यपित्रे पितृषष्ट्याय ते नमः। ॐ नमः स्कन्धरूपाय कार्याननाय ते नमः। ॐ नमः शिवपुत्राय सर्वपूज्याय ते नमः। ॐ नमश्चाग्रजार्चाय लड्डुकाद्याय ते नमः। ॐ नमो विघ्ननाशाय मूषकासनिने नमः। ॐ नमो हेतिलाभाय चिरजीवाय ते नमः। ॐ नमो दिव्यवर्ष्मणे भव्यवर्मणे ते नमः। ॐ नमः कवचाप्याय वचो अव्ययाय ते नमः। ॐ नमो मङ्गलाढ्याय भक्तिदार्ढ्याय ते नमः। ॐ नमः श्रीगणेशाय श्रीकृष्णाय नमो नमः। इति स्तुत्वा नरो भक्त्या अमरो भवति मोक्षगः। गणेशवृत्तमित्युक्तं किं भूयः श्रोतुमिच्छसि। श्रीलक्ष्मीनारायणीयसंहितायां नारायणप्रोक्तं गणेशकवचं सम्पूर्णम्। श्रीगणपत्यथर्वशीर्षं हरिः ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तत्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः। त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः। त्वमवस्थात्रयातीतः। त्वं देहत्रयातीतः। त्वं कालत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरों। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम्। एतत्तव मनुष्यरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः। सैषा गणेशविद्या गणकऋषिः निचृद्गायत्री छन्दः गणपतिर्देवता। ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्।
एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। फलश्रुतिः एतदथर्वशीर्षं योधीते स ब्रह्मभूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात्रमुच्यते सायमधीयानो दिवसकृतं पापमनाशयति प्रातरधीयानो रात्रिकृतं पापमनाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्याय न देयं यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिभिषिञ्चति स वाग्मी भवति चतुर्थ्यामस्नं जपति स विद्यावान् भवति स यशोवान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैष्णवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं वेद इत्युपनिषत्। शान्तिमन्त्रः ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ऋणहरणगणेशस्तोत्रम् कैलासपर्वते रम्ये शम्भुं चन्द्रार्धशेखरं षडाम्नाय समायुक्तं पप्रच्छ नगकन्यका पार्वत्युवाच देवेश परमेशा न सर्वशास्त्रार्थपारग उपायं ऋणनाशाय कृपया वद साम्प्रतं। श्रीशिव उवाच सम्यक् पृष्ट्वं त्वया भद्रे लोकानां हितकाम्यया तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय। ॐ अस्य श्रीऋणहरणमहागणपतिस्तोत्रस्य सदाशिवऋषिः अनुष्टुप् छन्दः। श्रीऋणहर महागणपतिर्देवता ग्लौं बीजं गः शक्तिः गौं कीलकं मम ऋणनाशने जपे विनियोगः। ॐ गणेशाङ्गुष्ठाभ्यां नमः ऋणं छिन्धि तर्जनीभ्यां नमः वरेण्यं मध्यमाभ्यां नमः हुं अनामिकाभ्यां नमः नमः कनिष्ठिकाभ्यां नमः फट् करतलकरपृष्ठाभ्यां नमः। ध्यानं सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवं। पञ्चपूजाः सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः
सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकशिप्वादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। फडन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। मन्त्रो यथा ॐ गणेश ऋणं छिन्धि वरेण्यं हुं नमः फट्। इमं मन्त्रा पठेदन्ते ततश्च शुचिभावनः। 21संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत्। अस्यैवायुतसंख्याभिः पुरश्चरणमीरितं लक्षमावर्तनात् सम्यग् वाञ्छितं फलमापुनुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। ऋणहरण महागणपतिस्तोत्रं सम्पूर्णम्। नारायणप्रोक्तं गणेशकवचं 10,00,000 जपेनैव सिद्धं तु कवचं भवेत्। संसारमोहकस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दो बृहति च देवो लम्बोदरः स्वयं। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। ॐ गं हुं श्रीगणेशाय स्वाहा मे पातु मस्तकम्। 32 मन्त्रो ललाटं मे सदावतु। ॐ ह्रीं श्रीं गमिति वै सततं पातु लोचने। तालुकं पातु विघ्नेशः सततं च धरातले। ॐ ह्रीं श्रीं क्लीमिति परं सन्ततं पातु नासिके। ॐ गौं गं शूर्पकर्णाय स्वाहा पात्वधरौ मम। दन्तांश्च तालुके जिह्वां पातु मे 16 ॐ लं श्रीलम्बोदरायेति स्वाहा गण्डौ सदावतु। ॐ क्लीं ह्रीं विघ्ननाशाय स्वाहा कर्णौ सदावतु। ॐ श्रीं गं गजाननायेति स्वाहा स्कन्धं सदावतु। ॐ ह्रीं विनायकायेति स्वाहा पृष्ठं सदावतु। ॐ क्लीं ह्रीमिति काङ्कलं पातु वक्षस्थलं परं। करौ पादौ सदा पातु सर्वाङ्गं विघ्ननाशकृत्। प्राच्यां लम्बोदरः पातु चाग्नेयां विघ्ननायकः। दक्षिणे पातु विघ्नेशो नैऋत्यां तु गजाननः। पश्चिमे पार्वतीपुत्रो वायव्यां शङ्करात्मजः। कृष्णस्यांशश्चोत्तरे च परिपूर्णतमस्य च। ऐशान्यामेकदन्तश्च हेरम्बः पातु चोर्ध्वतः। अधो गणाधिपः पातु सर्वपूज्यश्च सर्वतः। स्वप्ने जागरणे चैव पातु मां योगिनां गुरुः। इत्येतत् कवचं कृष्णो गोलोके दात् स्वयं तु मे। मया नारायणेनात्र यमादिसुरसन्निधौ शनैश्चरायार्पितं तत्सर्वसङ्कटतारकं। तदवेदं महालक्ष्मी सर्वेभ्यः श्रावितं मया। गुरुमभ्यर्च्य विधिवत् कवचं धारयेत्तु यः। कण्ठे वा दक्षिणे बाहौ सोऽपि विष्णुसमो भवेत्। सर्वत्र विजयी पूज्यो भवेत् ग्रहणमात्रतः। भूतप्रेतपिशाचाश्च कूष्माण्डा ब्रह्मराक्षसाः। डाकिनी योगिनी यक्ष वेताला भैरवादयः।
बालग्रहाश्चैव क्षेत्रपालादयस्तथा वर्मणः शब्दमात्रेण पलायन्ते तु भीरवः ऋजवे गुरुभक्ताय स्वशिष्याय प्रकाशयेत् अथ गणेशदेवास्याष्टकं वक्ष्ये सुखप्रदं यत्पाठकं स्वयं कृष्णो गणेशोऽवति सर्वदा। ॐ नमोऽन्तः सुसत्त्वाय शिवसत्त्वाय ते नमः। ॐ नमः कृष्णरूपाय शैलजाङ्गाय ते नमः। ॐ नमो वृद्धिविप्राय सत्त्वसंस्थाय ते नमः। ॐ नमः पिण्डरूपाय न्यस्तचित्ताय ते नमः। ॐ नमः सिद्ध्यधिष्ठाय सर्वविद्याय ते नमः। ॐ नमो गोपुरत्रात्रे मात्राज्ञापाय ते नमः। नमोऽस्त्वलक्ष्यपित्रे पितृषष्ट्याय ते नमः। ॐ नमः स्कन्धरूपाय कार्याननाय ते नमः। ॐ नमः शिवपुत्राय सर्वपूज्याय ते नमः। ॐ नमश्चाग्रजार्चाय लड्डुकाद्याय ते नमः। ॐ नमो विघ्ननाशाय मूषकासनिने नमः। ॐ नमो हेतिलाभाय चिरजीवाय ते नमः। ॐ नमो दिव्यवर्ष्मणे भव्यवर्मणे ते नमः। ॐ नमः कवचाप्याय वचो अव्ययाय ते नमः। ॐ नमो मङ्गलाढ्याय भक्तिदार्ढ्याय ते नमः। ॐ नमः श्रीगणेशाय श्रीकृष्णाय नमो नमः। इति स्तुत्वा नरो भक्त्या अमरो भवति मोक्षगः। गणेशवृत्तमित्युक्तं किं भूयः श्रोतुमिच्छसि। श्रीलक्ष्मीनारायणीयसंहितायां नारायणप्रोक्तं गणेशकवचं सम्पूर्णम्। श्रीगणपत्यथर्वशीर्षं हरिः ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरों। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तव मनुष्यरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपं। नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निचृद्गायत्री छन्दः गणपतिर्देवता। ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं
भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। फलश्रुतिः एतदथर्वशीर्षं योधीते स ब्रह्मभूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात्रमुच्यते सायमधीयानो दिवसकृतं पापमनाशयति प्रातरधीयानो रात्रिकृतं पापमनाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्याय न देयं यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिभिषिञ्चति स वाग्मी भवति चतुर्थ्यामस्नं जपति स विद्यावान् भवति स यशोवान् भवति इत्यथर्वणवाक्यं। ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैष्णवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं वेद इत्युपनिषत्। शान्तिमन्त्रः ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ऋणहरणगणेशस्तोत्रम् कैलासपर्वते रम्ये शम्भुं चन्द्रार्धशेखरम् षडाम्नाय समायुक्तं पप्रच्छ नगकन्यका पार्वत्युवाच देवेश परमेशा न सर्वशास्त्रार्थपारग उपायं ऋणनाशाय कृपया वद साम्प्रतं। श्रीशिव उवाच सम्यक् पृष्ट्वं त्वया भद्रे लोकानां हितकाम्यया तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय। ॐ अस्य श्रीऋणहरणमहागणपतिस्तोत्रस्य सदाशिवऋषिः अनुष्टुप्छन्दः। श्रीऋणहर महागणपतिर्देवता ग्लौं बीजं गः शक्तिः गौं कीलकं मम ऋणनाशने जपे विनियोगः। ॐ गणेशाङ्गुष्ठाभ्यां नमः ऋणं छिन्धि तर्जनीभ्यां नमः वरेण्यं मध्यमाभ्यां नमः हुं अनामिकाभ्यां नमः नमः कनिष्ठिकाभ्यां नमः फट्कर्तलकरपृष्ठाभ्यां नमः। ध्यानं सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवं। पञ्चपूजाः सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। हिरण्यकशिप्वादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे।
महिषस्य वधे देव्या गणनाथः प्रपूजितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च स्वसिद्धये। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम्। एकवारं पठेन्नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। फडन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। मन्त्रो यथा ॐ गणेश ऋणं छिन्धि हुं नमः फट्। इमं मन्त्रा पठेदन्ते ततश्च शुचिभावनः। 21 पुरश्चरणमीरितं। सहस्रावर्तनात् सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत्। अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं। लक्षमावर्तनात् सम्यग् वाञ्छितं फलमापुनुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। ऋणहरण महागणपतिस्तोत्रं सम्पूर्णम्। नारायणप्रोक्तं गणेशकवचं। 10 लक्षजपेनैव सिद्धं तु कवचं भवेत्। संसारमोहकस्यास्य कवचस्य प्रजापतिः। ऋषिश्छन्दो बृहति च देवो लम्बोदरः स्वयं। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। ॐ गं हुं श्रीगणेशाय स्वाहा मे पातु मस्तकम्। 32 मन्त्रो ललाटं मे सदावतु। ॐ ह्रीं श्रीं गमिति वै सततं पातु लोचने। तालुकं पातु विघ्नेशः सततं च धरातले। ॐ ह्रीं श्रीं क्लीमिति परं सन्ततं पातु नासिके। ॐ गौं गं शूर्पकर्णाय स्वाहा पात्वधरौ मम। दन्तांश्च तालुके जिह्वां पातु मे 16 ॐ लं श्रीलम्बोदरायेति स्वाहा गण्डौ सदावतु। ॐ क्लीं ह्रीं विघ्ननाशाय स्वाहा कर्णौ सदावतु। ॐ श्रीं गं गजाननायेति स्वाहा स्कन्धं सदावतु। ॐ ह्रीं विनायकायेति स्वाहा पृष्ठं सदावतु। ॐ क्लीं ह्रीमिति काङ्कलं पातु वक्षस्थलं परं। करौ पादौ सदा पातु सर्वाङ्गं विघ्ननाशकृत्। प्राच्यां लम्बोदरः पातु चाग्नेयां विघ्ननायकः। दक्षिणे पातु विघ्नेशो नैऋत्यां तु गजाननः। पश्चिमे पार्वतीपुत्रो वायव्यां शङ्करात्मजः। कृष्णस्यांशश्चोत्तरे च परिपूर्णतमस्य च। ऐशान्यामेकदन्तश्च हेरम्बः पातु चोर्ध्वतः। अधो गणाधिपः पातु सर्वपूज्यश्च सर्वतः। स्वप्ने जागरणे चैव पातु मां योगिनां गुरुः। इत्येतत्कवचं कृष्णो गोलोके दात् स्वयं तु मे। मया नारायणेनात्र यमादिसुरसन्निधौ शनैश्चरायार्पितं तत्सर्वसङ्कटतारकं। तदवेदं महालक्ष्मी सर्वेभ्यः श्रावितं मया। गुरुमभ्यर्च्य विधिवत् कवचं धारयेत्तु यः। कण्ठे वा दक्षिणे बाहौ सोऽपि विष्णुसमो भवेत्। सर्वत्र विजयी पूज्यो भवेत् ग्रहणमात्रतः। भूतप्रेतपिशाचाश्च कूष्माण्डा ब्रह्मराक्षसाः। डाकिनी योगिनी यक्ष वेताला भैरवादयः। बालग्रहाश्चैव क्षेत्रपालादयस्तथा। वर्मणः शब्दमात्रेण पलायन्ते तु भीरवः। ऋजवे गुरुभक्ताय स्वशिष्याय प्रकाशयेत्।
अथ गणेशदेवास्याष्टकं वक्ष्ये सुखप्रदं यत्पाठकं स्वयं कृष्णो गणेशोऽवति सर्वदा। ॐ नमोऽन्तः सुसत्त्वाय शिवसत्त्वाय ते नमः। ॐ नमः कृष्णरूपाय शैलजाङ्गाय ते नमः। ॐ नमो वृद्धिविप्राय सत्त्वसंस्थाय ते नमः। ॐ नमः पिण्डरूपाय न्यस्तचित्ताय ते नमः। ॐ नमः सिद्ध्यधिष्ठाय सर्वविद्याय ते नमः। ॐ नमो गोपुरत्रात्रे मात्राज्ञापाय ते नमः। नमोऽस्त्वलक्ष्यपित्रे पितृषष्ट्याय ते नमः। ॐ नमः स्कन्धरूपाय कार्याननाय ते नमः। ॐ नमः शिवपुत्राय सर्वपूज्याय ते नमः। ॐ नमश्चाग्रजार्चाय लड्डुकाद्याय ते नमः। ॐ नमो विघ्ननाशाय मूषकासनिने नमः। ॐ नमो हेतिलाभाय चिरजीवाय ते नमः। ॐ नमो दिव्यवर्ष्मणे भव्यवर्मणे ते नमः। ॐ नमः कवचाप्याय वचो अव्ययाय ते नमः। ॐ नमो मङ्गलाढ्याय भक्तिदार्ढ्याय ते नमः। ॐ नमः श्रीगणेशाय श्रीकृष्णाय नमो नमः। इति स्तुत्वा नरो भक्त्या अमरो भवति मोक्षगः। गणेशवृत्तमित्युक्तं किं भूयः श्रोतुमिच्छसि। श्रीलक्ष्मीनारायणीयसंहितायां नारायणप्रोक्तं गणेशकवचं सम्पूर्णम्। श्रीगणपत्यथर्वशीर्षं हरिः ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरों। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तव मनुष्यरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निचृद्गायत्री छन्दः गणपतिर्देवता। ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात्तरम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः।
नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। फलश्रुतिः एतदथर्वशीर्षं योधीते स ब्रह्मभूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात्रमुच्यते सायमधीयानो दिवसकृतं पापमनाशयति प्रातरधीयानो रात्रिकृतं पापमनाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्याय न देयं यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिभिषिञ्चति स वाग्मी भवति चतुर्थ्यामस्नं जपति स विद्यावान् भवति स यशोवान् भवति इत्यथर्वणवाक्यं। ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैष्णवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं वेद इत्युपनिषत्। शान्तिमन्त्रः ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः।